यथा अर्गला स्तोत्रम्। ॐ अस्य श्री अर्गला स्तोत्रमन्त्रस्य विष्णु ऋषिः अनुष्टुप् छन्दः श्री महालक्ष्मीर्देवता श्री जगदम्बा प्रीतये सप्तशती पाठाङ्गत्वेन जपे विनियोगः। ॐ नमश्चण्डिकाय। मार्कण्डेय उवाच ॐ जयन्ती मङ्गलाकाली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोऽस्तुते। जय त्वं देवी चामुण्डे जय भूतार्तिहारिणी जय सर्वगते देवी कालरात्रि नमोऽस्तुते। मधुकेतपवित्रावी विद्यातृवरदे नमः। रूपं देहि जयं देहि यशो देहि द्विसोजहि। महिषासुरनिर्णांसि भक्तानां सुखदे नमः। रूपं देहि जयं देहि यशो देहि द्विसोजहि। रक्तबीजवधे देवी चण्डमुण्डविनाशिनी। रूपं देहि जयं देहि यशो देहि द्विसोजहि। शुम्भस्येव निशुम्भस्य धूम्राक्षसमर्दिनी। रूपं देहि जयं देहि यशो देहि द्विसोजहि। वन्दिताग्र्युगे देवी सर्वसौभाग्यदायिनी। रूपं देहि जयं देहि यशो देहि द्विसोजहि। अचिन्त्यरूपचरिते सर्वशत्रुविनाशिनी। रूपं देहि जयं देहि यशो देहि द्विसोजहि। न तेभ्यः सर्वदा भक्त्या चण्डिके दुरितापहे। रूपं देहि जयं देहि यशो देहि द्विसोजहि। स्तुवक्त्यो भक्तिपूर्वं त्वां चण्डिके व्याधिनाशिनी। रूपं देहि जयं देहि यशो देहि द्विसोजहि। चण्डिके सततं ये त्वं मर्चयन्त्यः भक्तिः। रूपं देहि जयं देहि यशो देहि द्विसोजहि। देहि सौभाग्यमारोग्यं देहि मे परमं सुखम्। रूपं देहि जयं देहि यशो देहि द्विसोजहि। विदेहि द्विषतां नाशं विदेहि बलमच्चकेह। रूपं देहि जयं देहि यशो देहि द्विसोजहि। विदेहि देवी कल्याणं विदेहि परमं श्रियं। रूपं देहि जयं देहि यशो देहि द्विसोजहि। सुरासुरशिरोरत्ननिकृष्टचरणिम्बिके। रूपं देहि जयं देहि यशो देहि द्विसोजहि। विद्यावन्तं यशस्वन्तं लक्ष्मीवन्तं जनं कुरु। रूपं देहि जयं देहि यशो देहि द्विसोजहि। प्रचण्डदैत्यदर्पत्ने चण्डिके प्रणताय मे। रूपं देहि जयं देहि यशो देहि द्विसोजहि। चतुर्भुजे चतुर्वक्त्र संस्कृते परमेश्वरी। रूपं देहि जयं देहि यशो देहि द्विसोजहि। कृष्णेन संस्तुते देवी सस्वप्तक्त्या सदाम्बिके। रूपं देहि जयं देहि यशो देहि द्विसोजहि।
हिमाचलसुतानाथ संस्कृते परमेश्वरी रूपं देहि च यं देहि यशो देहि द्विसूजहि इंद्राणीपतिशब्दावपूजिते परमेश्वरी रूपं देहि च यं देहि यशो देहि द्विसूजहि देवी प्रचण्डदोर्दण्डदैत्यदर्पविनाशिनी रूपं देहि च यं देहि यशो देहि द्विसूजहि देवी भक्तजनोद्दामदत्तानन्दोदयम्बिके रूपं देहि च यं देहि यशो देहि द्विसूजहि पत्नीं मनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारसागरस्य कुलोत्तवाम् इदं स्तोत्रं पठित्वा तु महास्तोत्रं पठेन्नरः स तु सप्तशतीसङ्ख्यावर्माप्नोति सम्पदाम् इति देव्या अर्गलास्तोत्रं सम्पूर्णम्।